ॐ नमो वेङ्कटेशाय अन्दर्के नमस्कारम् ईरो वीडियो श्रीनृसिंहमन्त्रराजपादस्तोत्रम् ॐ पार्वत्युवाच मन्त्राणाम् परमं मन्त्रम् गुह्यानाम गुह्यमेव च ब्रूहि तत् त्वं मन्त्रस्य दुर्लभम् शङ्कर उवाच वृत्तोत्फुल्लविशालाक्षम् विपक्षयदीक्षितम् निनादत्रस्तविश्वाण्डम् विष्णुम् उग्रं नमाम्यहम् सर्वैरवध्यताम् प्राप्तम् सबलौघम् दितेः सुतं नखाग्रेः सकलीचक्रे यस्तं वीरं नमाम्यहम् पदावष्टब्दपातालम् मूर्धाविष्टत्रिविष्टपं भुजप्रविष्टाष्टदिशम् महाविष्णुं नमाम्यहम् योतिं श्यर्केन्दुनक्षत्रा ज्वलनादीन्यनुक्रमात् ज्वलन्ति तेजसा यस्य तम तम् ज्वलं तं नमाम्यहम् सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति नमाम्यात्यम् तमहं मुखं, नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्टं, तं नृसिंहं नमाम्यहम् यन्नामस्मरणाद्भीताः भूतवेताळराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणम् तम् नमाम्यहम् सर्वे प्रियम् समाश्रित्य सकलम् भद्रमश्नुते श्रिया च भद्रया जुष्णो यस्तम् भद्रं नमाम्यहम् साक्षात् स्वकाले सम्प्राप्तम् मृत्युम् शत्रुगणान्वितम् भक्तानाम् नाशयेद्यस्तु मृत्युमृत्युम् नमाम्यहम् नमस्कारात्मकं यस्मै विधायात्मनिवेदनं त्यक्तदुःखो किलान् कामान् अस्नन्तं तं नमाम्यहं दासभूताः स्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहम् शङ्करेणादरात् प्रोक्तम् पदानाम् तत्त्वमुत्तमम् त्रिसन्ध्यम् यः पठेत् तस्य श्रीविद्यायुश्च वर्धते ఇది శ్రీ నృసింహ మంత్ర పద స్తోత్రం సంపూర్ణం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోనట్లయితే సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్ లైక్ షేర్ కామెంట్ మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం ధన్యవాదములు